श्रीसूक्तम्। श्रीगणेशाय नमः। हरि ओम। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह। ताम् आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्च पुरुषान्हनम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी चुषताम्। कामसोस्मिता हिरण्यप्राकारां मारदां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपेतु मा देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामला ज्येष्ठाम् अलक्ष्मी नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्णुद मे गृहात्। गन्धद्वारा दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं। मनसः काममाकुर्तिः वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दं श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे निचदेवी मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह। आर्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह। ताम् आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्देयं पुरुषान्हनं यः शुचिप्रयतो भूत्वा जुह्यादाज्यमन्वहम्। सूक्तं पञ्चदर्शं च श्रीकामः सततं जपेत्। पद्मानने पद्म उरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्यम्। अश्वदाये गोदाये धनदाये महाधने धनं मे लभता देवी सर्वकामाश्च देहि मे। पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकुले त्वत्पादपद्ममयी सन्निधस्तव। पुत्रं पौत्रं धनं धान्यं हस्तश्वादिगवे रथं प्रजानां भवसि माताम् आयुष्यमतं करोतु मे। धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे। वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्। सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। विष्णुपत्नीं क्षमादेवी माधवीं माधवप्रियां लक्ष्मीप्रियसखीं देवीं नमामच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीर्वर्चस्वमायुष्यमारोग्यमाविधात् शोभनां महीयते। धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम्।